ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। सर्वेषां जनानां सह कुटुम्बानां क्षेमस्थैर्यवीर्यविजयायरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं समस्तकार्याणि निर्विघ्नेन परिसमाप्त्यर्थं यदाशक्ति महागणपति अष्टोत्तरशतनामार्चनम् अद्य करिष्ये। ध्यानम्। सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो विनायकः धूमकेतुर्गणाध्यक्ष पालचन्द्रो गजाननः वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्दपूर्वजः।